नीलपुरनिवास पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ भ्रामरी नाथ कर्तव्यं दैवमानिकम्। श्रीशैलपुरनिवास पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ भ्रामरी नाथ कर्तव्यं दैवमानिकम्। उत्तिष्ठोत्तिष्ठ गौरीश उत्तिष्ठ नागभूषणा। उत्तिष्ठ ज्योतिर्लिङ्गा त्रैलोक्यं पावनं कुरु। मातः प्रसीद सदया माधुर्यमूर्ते शिवे प्रेमानुरागरञ्जितपदे वात्सल्यदीप्ते भ्रामरी नामरूपे श्रीशैलनाथ दयिते तव सुप्रभातम्। तव सुप्रभातमरविन्दलोचने महाद्भुत भ्रामरी नामयुक्ते महामते सर्वजनपूजितपदे श्रीशैलनाथ दयिते दयानिधे। सप्तर्षिगणा समुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदाय तव चरणयुगमर्चयितुम् प्रपन्नाः श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम्। गायन्ति विबुधाः तव नाम स्तोत्रम् पठन्ति प्रमदाः भवनमकचमकम् द्वारे वसन्ति जनास्तव दर्शनार्थम् श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम्। सुप्रभात किरणाः पूर्वाद्रिपीठे भेरी निनादडमरुध्वनिकम्पनाः प्रहृष्टमनाः सद्भक्तवर्याः श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम्। संसिद्धाः गन्धर्वकिन्नरयक्षगणाः संसिद्धमभिषेकादि अभ्यङ्गनस्नानतीर्थाः समलङ्कृततोरणाः बिल्वदलहाराः श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम्।